अथ द्वितीयोऽध्यायः केन्द्र त्रिकोणपते संबंधे परस्परम इतरैरपसंगा चेद् विशेष फलदायकः प्रथम सात संबंधो दृष्टिजसु द्वितीयक तृतीयस्तेकदो दृष्टिः तेकत्र चतुर्थकः केन्द्र त्रिकोण नेतारो दोषयुक्तावपि स्वयं संबंध मात्रान् बलिनो भवेताम् योगगानको निवसेताम् वेत्तेन ताउभूधर्मकर्मणो एकत्रानन्तरो वापि वसेत् योगगानको त्रिकोणादिभयोर्बन्धे संबंधेन केन चिद्बलिनः केन्द्रनाथस्य भवेदपि सुयोगकेन तथा समी भवेद् प्रायशो योगकारिणो दशा द्वितीय बन्धगतसद्युत्सुकारिणाम् योगकारकसम्बन्धापापिनो विग्रहासुरः तन्तद्भुक्तानुसारेण निषेधयुर्योगजम्फलान् केन्द्रत्रिकोणादिभयोरकेन्द्रयोरयोगकारिणान्नत्रिकोणपतना सम्बन्धो यदि किम्वरां यदि केन्द्रत्रिकोणे वा निवसेतां तमो गृहोनाथेनान्नतरेणापि वसेदेद्योगकारको धर्मकर्माधिनेतारुरन्ध्रलाभादिभूषति तयोः सम्बन्धमात्रेण न योगं लभते नरः अथ तृतीयोऽध्यायः अष्टमी आयुषः स्थानमष्टमादष्टम् च तयोरपि व्यवस्थानमार्गस्थान उच्यते तत्राप्याद्वव्यवस्थानात् द्वितीयम् बलवर्धनम् तदीशि दुःसूत्र कटाः पापिस्तेन संयुताः तेषाम् दशा विभागेषु सम्भवे निधनम् नृणाम् तेषाम् असम्भवे साक्षात् व्ययादीशदशा स्वव्यलाभे पुनरेतेषाम् सम्बन्धेन महेशितुः क्वचित् शुभानाम् च दशायष्टमेष दशासु च केवलानाम् च पापानाम् दशासु निधनम् क्वचित् कल्पनीयम् उदीर्णिणाम् मार्गाणाम् दर्शने मार्गैः स